ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ
अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। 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 अञ्जनीसुताय विद्महे
वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि
तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्।
अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनेसुताय विद्महे
वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि
तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्। अञ्जनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुति प्रचोदयात्।
अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। ॐ अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्। अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो मारुतिः प्रचोदयात्।